ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಪ್ರತಿಪಕ್ಷದ ಆರನೇ ದಿನದಂದು ಷಷ್ಠಿಯನ್ನು ಆಚರಿಸಲಾಗುತ್ತದೆ ಷಷ್ಠಿಯ ತಿಥಿಯೆಂದೇ ಕಾರ್ತಿಕೇಯ ದೇವರು ಅಸುರರನ್ನು ಸಂಹರಿಸಿದ್ದು ಇವತ್ತು ನಾವು ಶ್ರೀ ಕಾರ್ತಿಕೇಯಾಷ್ಟಕಂ ಅನ್ನುವ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಸರ್ತಿ ಕೇಳಿದರೆ ತಪಸ್ಸು ಮಾಡಿದಷ್ಟೇ ಫಲಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಸಕಲ ಸಂಪತ್ತು ದೊರೆಯುತ್ತದೆ ಆರೋಗ್ಯ ರಕ್ಷಣೆಯಾಗುತ್ತದೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಬರುವ ಅಡೆತಡೆಗಳನ್ನು ಈ ಮಂತ್ರ ದೂರ ಮಾಡುತ್ತದೆ ಇಂದಿನ ಜ್ಞಾನಾಮೃತ ಹೀಗಿದೆ ಯಾವತ್ತೂ ನಕಾರಾತ್ಮಕ ವಿಚಾರಗಳ ಬಗ್ಗೆಯೇ ಯೋಚಿಸಿ ಆಗ ನಿಮ್ಮ ಸುತ್ತಮುತ್ತಲಿನ ವಾತಾವರಣ ಸಕಾರಾತ್ಮಕತೆಯಿಂದ ತುಂಬುತ್ತದೆ ಮತ್ತು ಜೀವನದಲ್ಲಿ ಶುಭ ಘಟನೆಗಳೇ ನಡೆಯುತ್ತವೆ ಭಕ್ತರೇ ನೀವು ಚಾನೆಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಜೈ ಕಾರ್ತಿಕೇಯ ದೇವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानां प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानां प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानां प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानां प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय <tap> तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानां प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानां प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् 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 प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय <ँण>। नमः तप्तस्वरूपाय तपोधनाय तपःफलानां प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय <tap> तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः ना तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री ना सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः ना तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपःफलानाम् प्रतिपादकाय ॐ सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्रीसुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः तप्तस्वरूपाय तपोधनाय तपः फलानाम् प्रतिपादकाय ॐ श्री सुब्रह्मण्याय नमः